साम्राट् अशोकः चाणक्यस्य साहाय्येन चन्द्रगुप्तः मगधदेशस्य राजा सन् मौर्यवंशाधिपत्यम् आरब्धवान्। चन्द्रगुप्तस्य दिवङ्गतेः अनन्तरं तदीयः पुत्रः बिन्दुसारः राजा जातः। कदाचित् कश्चन निर्धनः ब्राह्मणः सुभद्रानामिकया स्वपुत्र्या सह आगत्य एषा महाराज्ञी भविष्यति इति ज्योतिषिकैः उक्तम् अस्ति इति उक्त्वा पुत्रीं राज्ञे समर्प्य एषा भवता परिणीतव्या इति प्रार्थितवान्। यद्यपि राजा तस्मिन् क्षणे एतं प्रस्तावम् अङ्गीकृतवान्, तथापि राज्यव्यवहारे निमग्नः सः एतं विषयं विस्मृतवान् एव। वर्षद्वयानन्तरं कथञ्चित् तेन एषः विषयः स्मृतः। तत्क्षणे एव सः सङ्कल्पितवान् यत् सूर्यास्तात् पूर्वम् एव मया एषा परिणीतव्या इति। तदनन्तरं राजाज्ञाम् अनुसरन्तः भटाः राजा सुभद्रां परिणेष्यति इति वार्तां राज्ये सर्वत्र प्रसारितवन्तः। पाटलीपुत्रस्य मार्गाः कदलीवृक्षैः, आम्रतोरणैः, विविधवर्णीयैः पुष्पैः, रङ्गवल्लीभिः च विशेषतः अलङ्कृताः। पुत्री कथम् अस्ति इति द्रष्टुम् इच्छन् सुभद्रायाः पिता तस्मिन् दिने सौभाग्यवशात् राजधानीम् आगतवान् आसीत्। आगमनसमनन्तरम् एव तेन विवाहवार्ता श्रुता, विवाहसन्नाहः च दृष्टः। एतत् सर्वं दृष्ट्वा सः नितरां सन्तुष्टः। वस्तुतः तु तम् आनेतुम् एव राजभटाः तदीयं ग्रामं प्रति प्रस्थिताः आसन्। राजधान्याम् एव तं दृष्ट्वा ते महता आदरेण तं राजभवनं नीतवन्तः। आस्थानज्योतिषिकैः निर्दिष्टे मुहूर्ते वाद्यघोष वेदघोष पुरस्सरं सुभद्रा बिन्दुसारयोः विवाहः महता वैभवेन प्रवृत्तः। वर्षद्वयं यावत् या सुभद्रा राजभवने परिचारिकाजीवनं यापितवती आसीत्, सा एव सर्वालङ्कारभूषिता महाराज्ञी जाता अस्ति। तस्याः इष्टानिष्टादीनां परिपालनार्थं बहव्यः परिचारिकाः सन्ति इदानीं। तस्याः वासार्थम् एव विशालम् एकं भवनं सज्जीकृतम् अस्ति अपि। सुखसन्तोषादीनां प्राप्त्या तस्याः जीवनं सुखमयं भवेत् एव खलु, किन्तु सुभद्रायाः जीवनं तथा न जातम्। पदे पदे अन्याः राज्ञः कटुवचनैः तां बहुधा खेदयन्ति स्म। अहो, भिक्षुकस्य पत्नी महाराज्ञी जाता अस्ति इति काचित् वदति चेत् अन्या वदति स्म, निर्धनब्राह्मणपुत्री अपि एवं महाराज्ञी पदवीं प्राप्तुं यदि अर्हेत्, तर्हि किम् अस्माकं राजकुलजन्मना काचः कदापि काञ्चनं भवितुं न अर्हति इति। अन्यानुग्रहात् प्राप्तं सौभाग्यं चिरकालं न तिष्ठेत्। यस्यां योग्यता नास्ति सा कियच्चिरं वा एवं महाराज्ञी इव व्यवहरेत्। सर्वं क्षणिकम् इति वदति स्म अपरा। एतादृशानि वचनानि उक्त्वा तिस्रः अपि उपहासपूर्वकं हसन्ति स्म। एतादृशानि असूयापूर्णानि उपहासवचनानि सुभद्रां खेदयन्ति स्म पुनः पुनः। तथापि सा सर्वं मौनं सहते स्म। महाराजं तु किमपि न वदति स्म सा, यतः तादृशः साधुस्वभावः आसीत् तस्याः। राजा तु सर्वदा शासनव्यवहारे एव निरतः भवति स्म। अतः अन्तःपुरस्य व्यवहारादीनां विषये अवधानं दातुं न शक्नोति स्म सः। सुभद्रायां प्रीतिमती काचित् वृद्धा परिचारिका एकान्ते अश्रूणि स्रावयन्तीं सुभद्राम् उद्दिश्य, आर्ये असूयाग्रस्ताः ताः तथा व्यवहरन्ति।
एतत् सर्वं स्मरन्त्या भवत्या एव दुःखं न अनुभोक्तव्यम्। यथा ताः तथैव भवती अपि राज्ञा यथाविधि परिणीता। अतः तासां यावान् अधिकारः अत्र अस्ति तावान् भवत्याः अपि अस्ति एव। अतः अलं चिन्तया इति सान्त्वनवचनानि वदति स्म। एतादृशवचनानि श्रुत्वा सुभद्रा मन्दहासं प्रकटयति स्म। तस्याः हासे सन्तोषः यावान् भवति स्म ततोऽप्यधिकं दुःखं भवति स्म। एवम् एव पुनरपि एकं वर्षम् अतीतम्। गर्भवती सुभद्रा 9 मासानन्तरम् एकं पुत्रं प्रसूतवती। वत्स, मां शोकसागरात् उद्धर्तुम् आगतः देवदूतः भवान्, अशोकः भवान् इति वदन्ती तं प्रीत्या आलिङ्गति स्म सुभद्रा। अशोकः इत्येव तस्य नाम निश्चितम् अभवत्। अशोकस्य जन्मतः पूर्वम् एव ज्येष्ठाभिः तिसृभिः राज्ञीभिः 5 पुत्राः प्राप्ताः आसन्। तेषु सुषेणः एव ज्येष्ठः। सर्वे तम् एव युवराजं भावयन्ति स्म। अधिकारिणः सर्वे तं महता आदरेण पश्यन्ति स्म। अतः तस्मिन् विशेषाहङ्कारः दृश्यते स्म। मया यथा उच्यते तथैव प्रवर्तेत सर्वम् अपि इति सः इच्छति स्म। स्वस्य इच्छायाः अनुगुणं व्यवहारम् अकुर्वतः सेवकान् कठोरं दण्डयति स्म अपि सः। एषः एव भावी राजा इति भावयन्तः सर्वे तस्य दौष्ट्यं मौनेन सहन्ते स्म। सुषेणः अशोकात् 3 वर्षैः ज्येष्ठः। राजपुत्राः सर्वे प्राप्तवयस्काः जाताः। कदाचित् यदा ते उद्याने विहरन्तः आसन् तदा कश्चन सेवकः आगत्य अशोकं नमस्कृतवान्। तावता तत्र आगतः सुषेणः तं बलात् ताडयित्वा पातयन् क्रोधेन आये माम् अपमानयति वा भवान् इति गर्जितवान्। सः सेवकः मन्दम् उत्थाय मया भवतः अपमाननं न कृतं खलु इति उक्तवान्। माम् आदौ अनमस्कृत्य एतं भिक्षुकीपुत्रं नमस्कृतवान् खलु भवान्, किम् एतत् मम अपमानकरं न इति कोपेन उक्तवान् सुषेणः। अग्रज, वचनानि अतिमर्यादानि मा भवन्तु। यथा भवतः माता मम पूज्या तथैव मम माता अपि भवता आदरेण द्रष्टव्या। मातरि अनादरवचनं न शोभते इति शान्तस्वरेण उक्तवान् अशोकः। अलं दुर्वचनेन भिक्षुककुले जातां राजकुमारः अहं कदापि आदरेण न पश्यामि। हंसीनां मध्ये स्थिता बकी इव अस्ति भवतः माता इति उपहासमिश्रितेन स्वरेण उक्तवान् सुषेणः। भ्रातः, आवाम् उभौ अपि बिन्दुसारस्य पुत्रौ। यथा भवतः माता तथैव मम माता अपि राज्ञा विधिवत् परिणीता। मम मातुः अपमाननं कृतं चेत् पितुः अपि अपमाननं कृतम् इव। एतत् अहं सर्वथा न सहे इति शान्ततया दृढस्वरेण उक्तवान् अशोकः। भवतः भवन्मातुः च अपमाननात् एव विशेषतृप्तिः मम। एतस्मात् अहं कदापि न विरमामि। मां किं वा कुर्यात् भवान् इति गर्वेण पृष्टवान् सुषेणः। कृतस्य अपराधस्य विषये भवान् क्षमां यथा प्रार्थयेत् तथा करिष्यामि अहम् इति वदन् किञ्चित् अग्रे गत्वा सुषेणस्य हस्तं गृहीत्वा निष्पीडयन् उन्नीतवान् अशोकः। तदा वेदनाम् असहमानः सुषेणः उच्चैः आक्रन्दनं कृतवान्। तथापि अशोकः स्वस्य ग्रहणं न शिथिलीकृतवान्। सेवकः धावन् उद्यानात् बहिः गत्वा समीपे स्थितं मन्त्रिणं सर्वं निवेदितवान्। मन्त्री अशोकसमीपम् आगत्य कृपया तं त्यजतु इति आज्ञामिश्रितस्वरेण प्रार्थितवान्।
अशोकः विना वचनं सुषेणस्य हस्तं त्यक्त्वा पार्श्वे स्थितवान्। अग्रजस्य एवं पीडनं किम् उचितम् इति अशोकं पृष्टवान् मन्त्री। एषः अग्रजः इव न व्यवहृतवान्, प्रत्युत अविवेकी शत्रुः इव व्यवहृतवान्। मातुः पितुः वा अवमाननम् अहं कदापि न सहे। इतः परं एषः एवं यदि व्यवहरेत् तर्हि हस्तं न कण्ठं निष्पीडयिष्यामि इति कोपेन उक्तवान् अशोकः। सुषेणः अशोकं क्रोधेन सकृत् दृष्ट्वा शरवेगेन ततः निर्गतवान्। एतस्य दर्शनात् मन्त्रिणः मनसि अभासत यत् एषः अग्रे कदाचित् वा अशोकस्य विषये प्रतीकारं साधयितुं प्रयत्नं कुर्यात् इति। नन्दनानां पराजये मौर्यवंशस्थापने च यः चन्द्रगुप्तस्य साहाय्यं कृतवान् आसीत् सः चाणक्यः बिन्दुसारस्य अपि प्रधानं मार्गदर्शकः आसीत्। राजकुमारयोः मध्ये यत् वैषम्यं प्रवर्धमानम् अस्ति तत् मन्त्री कदाचित् चाणक्यं विस्तरेण निवेदितवान्। आत्मीयानां बन्धुमित्राणां प्रशंसा प्रवृत्तेः कारणतः एव सुषेणः अमार्गे गच्छन् अस्ति। अशोकः तु इतोपि अल्पवयस्कः, योग्यः सहवासः प्राप्तः चेत् सः उत्तमः भवेत्। दुष्टसहवासात् दुष्टः अपि भवेत् कदाचित्। परिसरस्य प्रभावतः प्रचलिष्यति सर्वम् अपि इति गाम्भीर्येण उक्तवान् चाणक्यः। भवदुक्तं युक्तम् एव, किन्तु मम तु भाति यत् महाराजः सुषेणपक्षपाती एव अस्ति इति। अहङ्कारी यदि राजा भवेत् तर्हि मौर्यसाम्राज्यस्य हानिः एव सम्भवेत् इति भाति मम इति उक्तवान् मन्त्री। चाणक्यः क्षणकालस्य मौनस्य अनन्तरं ज्येष्ठपुत्रविषये महाराजस्य यः भ्रमः अस्ति सः आदौ निवारणीयः इति उक्तवान्। मन्त्री चाणक्यं नमस्कृत्य ततः निर्गतवान्। कदाचित् राजा चन्द्रशालायाम् आसीत्। तदा चाणक्यः तत्र आगतवान्। बिन्दुसारः आदरेण तं नमस्कृत्य उक्तवान्, आर्य, यदि भवान् भटद्वारा वार्तां प्रेषयेत् तर्हि अहम् एव भवद्दर्शनार्थम् उपस्थितः भवेयम् इति। भवत्पुत्रेषु मौर्यसिंहासनम् आरोढुं समर्थस्य उत्तराधिकारिणः चयनार्थं कालः सम्प्राप्तः अस्ति। एतस्य अंशस्य स्मारणं मम कर्तव्यम् इत्यतः अहम् अत्र आगतः इति उक्तवान् चाणक्यः। एतत् श्रुत्वा महता आश्चर्येण पृष्टवान् राजा, किं मम ज्येष्ठपुत्रः युवराजः सुषेणः मौर्यसिंहासनस्य विभूषणे समर्थः नास्ति इति। ज्येष्ठकुमारः एव सिंहासनस्य उत्तराधिकारी भवेत् इति तु परम्परागतः क्रमः, किन्तु सर्वदा एषः अनुसर्तुं न शक्यः। दक्षः एव कदाचित् सिंहासने उपवेशनीयः भवति, तेनैव राज्यस्य हितं सिद्ध्येत इति उक्तवान् चाणक्यः। मितभाषी चाणक्यः यत् वदति तत् विचिन्त्य एव वदति इति बिन्दुसारः जानाति स्म। ज्येष्ठपुत्रस्य सिंहासनारोपणे काचित् विप्रतिपत्तिः स्यात् इत्यतः एव चाणक्यः एवं वदन् अस्ति इति अवगतवान् बिन्दुसारः। राजन्, एतद्विषये त्वरा प्रदर्शनीया नास्ति। राज्यस्य सिंहासनं कस्मै अर्पणीयम् इति न निर्णीतम् इति राजकुमारान् उक्त्वा एतदर्थं वयं सर्वेषां व्यवहारं सुसूक्ष्मं परिशीलयन्तः स्मः इति सूचयतु। ज्येष्ठत्वकारणतः अहम् एव सिंहासनस्य उत्तराधिकारी अस्मि इति चिन्तयन् स्यात् सुषेणः। तस्य मनस्तः एषः भावः आदौ अपसारणीयः। परीक्षाः आयोज्य राजकुमाराणां शक्तिबुद्धिविवेकादीनि ज्ञातव्यानि इति उक्तवान् चाणक्यः। महात्मन्,
पूज्यः भवान् यथा चिन्तयति तथैव प्रचलतु। अद्यैव राजकुमाराणां परीक्षा क्रियते चेदपि न तत्र आक्षेपः मम इति उक्तवान् बिन्दुसारः। राजकुमाराणां परीक्षाविषये अपि चिन्तितं मया। श्वः सूर्योदयाभ्यन्तरे भवतः 6 अपि पुत्राः नगरस्य उत्तरदिशि स्थितस्य देवालयस्य समीपम् आगच्छन्तु। आगमनात् पूर्वं ते बलवर्धकम् आहारं संसेव्य इष्टतमम् उत्तमं वाहनम् आरुह्य आगच्छन्तु। आगत्य देवालयस्य प्राङ्गणे उत्तमे आसने तैः उपवेष्टव्यम्। एतान् अंशान् एकैकम् अपि पृथक् पृथक् सूचयतु भवान् इति उक्त्वा ततः निर्गतवान् चाणक्यः। चाणक्यस्य वचनस्य अनुगुणं पुत्रान् विषयं सूचितवान् बिन्दुसारः। अनन्तरदिने सूर्योदयात् पूर्वं राजा बिन्दुसारः, चाणक्यः, मन्त्रिणः, केचन प्रमुखाः अधिकारिणः च शिवालयस्य प्राङ्गणे सम्मिलिताः। सूर्योदयः यदा आसन्नः तदा राजकुमाराः एकैकशः तत्र आगताः। युवराजः सुषेणः अश्वयुगलेन उह्यमाने सुन्दरे रथे उपविश्य आगतवान्। द्वितीयः अलङ्कृतं गजम् आरुह्य आगतवान्। तृतीयः बलवन्तम् अश्वम् आरुह्य आगतवान्। चतुर्थः पञ्चमः च रमणीयायां शिबिकायाम् उपविश्य आगतवन्तौ। अन्ते अशोकः आगतवान्। सः किमपि वाहनं न आरूढवान् आसीत्। प्रत्युत पादाभ्यां चलन् समये तत्र उपस्थितः आसीत्। आलयमण्डपे राजभटाः राजकुमाराणाम् अपेक्षायाः अनुगुणम् आसनव्यवस्थां कृतवन्तः। उभौ राजकुमारौ आगमनसमये दन्तनिर्मितं सिंहासनम् एव आनीतवन्तौ आस्ताम्। तस्मिन् उपविष्टवन्तौ तौ। अन्यौ मृदुले तल्पे उपविष्टवन्तौ। अपरः उत्कृष्टे आसने उपविष्टवान्। अशोकः तु आसनं किमपि अनपेक्षमाणः स्वच्छायां भूमौ उपविष्टवान्। अशोकस्य व्यवहारं पश्यन्तः अन्ये राजकुमाराः परस्परमुखं पश्यन्तः उपहासितवन्तः। अशोकस्य व्यवहारः राज्ञी अपि आश्चर्यम् अजनयत्। चाणक्यः राजकुमाराणां समीपम् आगत्य पृष्टवान्, भवतां वाहनस्य आसनस्य च विषये अस्माभिः सर्वं प्रत्यक्षं दृष्टम् एव। आगमनात् पूर्वं केन कीदृशः आहारः सेवितः इति। राजकुमाराः आत्मना सेवितस्य आहारस्य विवरणं महता उत्साहेन निवेदितवन्तः। अन्ते चाणक्यः अशोकसमीपम् आगत्य, वत्स, राजकुमारस्य भवतः बहूनि यानानि भवन्ति एव, तथापि भवान् किमर्थं तानि परित्यज्य पादाभ्याम् एव अत्र आगतवान् इति पृष्टवान्। श्रीमन्, उत्तमं वाहनम् उपयोक्तव्यम् इति खलु सूचना आसीत्। पादौ एव उत्तमवाहनायेते, अतः अहं तयोः एव उपयोगं कुर्वन् अत्र आगतवान् इति उक्तवान् अशोकः। भवतु नाम, आगमनात् पूर्वं भवता कीदृशः आहारः सेवितः इति पृष्टवान् चाणक्यः। कस्मिन् समये किं दत्तं चेत् बलं वर्धते इति माता सम्यक् जानाति। मम प्रस्थानसमये मात्रा मह्यं दधि दत्तम्। प्रतिवचनम् अनुक्त्वा तत् संसेव्य आगतः अहम् इति उक्तवान् अशोकः। रुक्षायां भूमौ उपविष्टवान् खलु भवान्? किम् एतत् एव भवतः अमूल्यम् आसनम् इति पुनरपि आश्चर्येण पृष्टवान् चाणक्यः। महात्मन्, जन्मभूमिः एव खलु गरीयसी, अतः अहं तां भूमिम् एव आसनत्वेन परिकल्पितवान् इति उक्तवान् अशोकः। एतत् श्रुत्वा अपूर्वाणि उत्तराणि एतानि इति उक्तवन्तः मन्त्रिणः अधिकारिणः च।
चाणक्यः मन्दहासपूर्वकं वत्स अभिनन्दनीयः भवान् इति वदन् प्रीत्या अशोकस्य स्कन्धे हस्तं स्थापितवान् अनुवर्तते